चतुष्षष्टिभैरवनामावलिस्तोत्रम्। ॐ ह्रीं हसिताङ्गो विशालाक्षो मार्तण्डो मोदकप्रियः स्वच्छन्दो विघ्नसन्तुष्टः खेचरः सचराचरः रुरुश्च क्रोधदंष्ट्रश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायः चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामपालः क्रोधो वै पिङ्गलक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रः पितामहाख्यश्च व्युन्मत्तो भटुनायकः शङ्करो भूतवेतालस्त्रिनेत्रस्त्रिपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरधरो योगीशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतकृतिस्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च मगारौद्रो दक्षिणो मुखरोस्तिरः संगारश्चातिरिक्ताङ्गकालाग्निश्च प्रियङ्करः घोरनादो विशालाङ्गो योगीशो दक्षसंस्थितः चतुष्षष्टिरूपधृक् देवो भैरवः स सदावतु। ह्रीं ॐ श्रीदेव्युवाच भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकम् भैरवं कवचं ब्रूहि यदि चास्ति कृपामयी प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः इत्थं देव्या वचः श्रुत्वा प्रहस्याति स्वयं प्रभुः उवाच वचनं तत्र देवदेवो महेश्वरः ईश्वर उवाच भटुककवचं दिव्यं शृणु मत्प्राणवल्लभे चण्डिकातन्त्रसत्त्वस्त्वं भटुकस्य विशेषतः तत्र मन्त्राख्यकक्षं तु देवस्वरूपकं शङ्खवर्णद्वयो ब्रह्मा भटुकं चन्द्रशेखरः आपदुद्धारणो देवो भैरवः परिकीर्तितः प्रवक्ष्यामि समासेन चतुर्वर्गप्रसिद्धये प्रणवं कामदं विद्यालज्जाबीजं च सिद्धिदं भटुकायेति विज्ञेयं महापातकनाशनम् आपदुद्धारणायेति त्वापदुद्धारणं नृणाम् कुरुद्वयं महेशानि मोगणे परिकीर्तितं वटुकाय महेशानि स्तम्भने परिकीर्तितं लज्जाबीजं तथा विद्यान्मुक्तिदं परिकीर्तितं द्वाविंशत्यक्षरो मन्त्रः क्रमेण जगदीश्वरी ॐ ह्रीं वटुकाय आपदुद्धारणाय कुरु कुरु वटुकाय ह्रीं अस्य श्री भटुक भैरव ब्रह्मकवचस्य भैरव ऋषिः अनुष्टुप् छन्दः श्री भटुक भैरवो देवता मम श्री भटुक भैरव प्रसाद सिद्ध्यर्थी जपे विनियोगः ॐ पातु शिरसि नित्यं पातु ह्रीं कण्ठदेशके भटुकाय पातु नाभौ चापदुद्धारणाय च कुरुद्वयं लिङ्गमूले त्वाधारे वटुकाय च सर्वदा पातु ह्रीं बीजं बाह्वोर्युगलमेव च षडङ्गसहितो देवो नित्यं रक्षतु भैरवः
ॐ ग्रीं वटुकाय सततं सर्वाङ्गं मम सर्वदा ॐ ग्रीं पादौ महाकालः पातु वीरासनो हृदि ॐ ग्रीं कालशिरः पातु कण्ठदेशे तु भैरवः गणराट् पातु जिह्वायाम् अष्टभिः शक्तिभिः सग दण्डपाणिर्गुह्यमूले भैरवी सहितस्तथा विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदा अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका असिताङ्गशिरः पातु ललाटं रुरुभैरवः चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः उन्मत्तभैरवः पातु हृदयं मम सर्वदा नाभिदेशे कपाली च लिङ्गे भीषणभैरवः संगारभैरवः पातु मूलाधारं च सर्वदा बाहुयुग्मं सदा पातु भैरवो मम कीलकम् हंसबीजं हृदि पातु सोगं रक्षतु पादयोः प्राणापानौ समानं च उदानं यानमेव च रक्षन्तु आरमूले च दशदिक्षु समन्ततः प्रणवः पातु सर्वाङ्गं लज्जाबीजं मगाभये इति श्रीब्रह्मकवचं भैरवस्य प्रकीर्तितम् चतुर्वर्गप्रदं नित्यं स्वयं देवप्रकाशितं यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमम् सदानन्दमयो भूत्वा लभते परमं पदम् य इदं कवचं देवि चिन्तयेन्मन्मुखोदितम् कोटिजन्मार्चितं पापं विनश्यति च तत्क्षणात् जलमध्येऽग्निमध्ये वा दुर्ग्रहे शत्रुसङ्कटे कवचस्मरणात् देवि सर्वत्र विजयी भवेत् भक्तियुक्तेन मनसा कवचं पूजयेत् यदि कामतुल्यस्तु नारीणां रिपूणां च यमोपमः तस्य पादाम्बुजद्वन्द्वं राज्ञां मुकुटभूषणम् तस्य भूतिं विलोक्यैव कुबेरोऽपि तिरस्कृतः अस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः इदं कवचमज्ञात्वा यो जपेत् पटुकं नरः न चाप्नोति फलं तस्य परं नरकमप्नुयात् मन्वन्तरत्रयं स्थित्वा तिर्यक्योनिषु जायते इह लोके महारोगी दारिद्र्येनादिपीडितः शत्रूणां वशको भूत्वा करपात्री भवेज्झटः देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पण्यरहितायालं भटुभक्तिरताय च यः परस्मै प्रदाता वै तस्य तस्याति सत्वरो आयुर्विद्या यशो धर्मं बलं चैव न संशयः इति ते कथितं देवि गोपनीयं स्वयोनिवत् ॐ अस्य श्री स्वर्णाकर्षण भैरव स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री स्वर्णाकर्षण भैरवो देवता ह्रीं बीजं क्लीं शक्तिः सः कीलकं मम दारिद्र्यनाशार्थे पाठे विनियोगः ब्रह्मर्षये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे स्वर्णाकर्षण भैरवाय नमः हृदि ह्रीं बीजाय नमः गुह्ये क्लीं शक्तये नमः पादयोः सः कीलकाय नमः नाभौ विनियोगाय नमः सर्वाङ्गे ह्रां क्रीं ग्रूं इति करषडङ्गन्यासः ध्यानं पारिजातद्रुमकान्तारे स्थिते माणिक्यमण्टपे सिंहासनगतं वन्दे भैरवं स्वर्णदायकं गाङ्गेयपात्रं डमरूं त्रिशूलं वरं करः सन्धदतं त्रिनेत्रं देव्यायुतं तप्तसुवर्णवर्ण स्वर्णाकर्षण भैरवमाश्रयामि
मन्त्रः ॐ ऐं ग्रीं श्रीं ऐं श्रीं आपदुद्धारणाय ह्रां ग्रीं ग्रूं अजामलवद्याय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ग्रीं ऐं नमस्तेस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय परात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः नमस्तेऽनेककण्ठाय ह्यनेकांशाय ते नमः नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय मगादेवाय ते नमः नमो दारिद्र्यकालाय मगासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः दिगम्बर नमस्तुभ्यं दिगेशाय नमो नमः नमोऽस्तु दैत्यकालाय पापकालाय ते नमः सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितामित्राय ते नमः नमस्ते रुद्रपुत्राय गणनाथाय ते नमः नमस्ते वीरवीराय मगावीराय ते नमः नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः नमस्ते घोरघोराय विश्वघोराय ते नमः नम उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः नमस्ते कामराजाय योषित्कामाय ते नमः दीर्घमाया स्वरूपाय महामायापते नमः सृष्टिमाया स्वरूपाय विसर्गाय संज्ञायिने रुद्रलोकेश पूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय मगादारिद्र्यनाशिने उन्मूलनकर्मटाय ह्यलक्ष्म्या सर्वदा नमः नमो लोकत्रयेशाय स्वानन्दनिगिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो मगाभैरवाय श्रीरूपाय नमो नमः धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः नमः सुवर्णवर्णाय मगापुण्याय ते नमः नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः नमस्ते बलरूपाय परेशां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमो निमादिसिद्धाय स्वर्ण अस्ताय ते नमः पूर्णचन्द्रप्रतीकाशवदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः नमः स्वर्णाभरपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे
चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमादसंस्थाय भगुस्वर्णप्रदायिने नमो येमादिकर्षाय भैरवाय नमो नमः स्तवेनाणेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविट्टशरणागतवत्सल श्रीभैरवदनाध्यक्ष शरणं त्वां भजाम्यहम् प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा फलश्रुतिः श्रीमहाभैरवस्येदं स्तोत्रसूक्तं सुदुर्लभम् मन्त्रात्मकं मगापुण्यं सर्वैश्वर्यप्रदायकम् यः पठेत् नित्यमेकाग्रं पातकैः स विमुच्यते लभते चामला लक्ष्मी अष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवम् स्वर्णराशिमवाप्नोति सिद्धिमेव स मानवः सन्ध्यायां यः पठेत् स्तोत्रं दशावृत्या नरोत्तमैः स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्येव तत्क्षणान्नास्ति संशयः सर्वदा यः पठेत् स्तोत्रं भैरवस्य मगात्मनः लोकत्रयं वशीकुर्यात् अचलं श्रियमाप्नुयात् न भयं लभते क्वापि विघ्नभूतादिसम्भव म्रियन्ते शत्रवो वश्यमलक्ष्मीन्नाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः अष्टपञ्चाशदानढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनं स्वर्णाकर्षणकारकः येन संजपेत् धीमान् स्तोत्रं वा प्रपठेत् सदा मगाभैरवसायुज्यं स्वान्तकाले भवेद्ध्रुवम् इति श्रीरुद्रयामलतन्त्रे स्वर्णाकर्षणभैरवस्तोत्रं सम्पूर्णम्।